विश्वधस्योमरुष्णियम् भवाभाजस्य संगते आप्यायस्व समेतते विश्वधस्योमरुष्णियम् भवाभाजस्य संगते श्री कामाक्षी समेत एकाम्बरेश्वर स्वामिने नमः। गोक्रावन्न अकारुषं धेष्णां रस्वस्य भाजिनः सुरभिनामुखाः करत्प्रणाम् तेजोसुधेवं वस्ववितोत्पन्नां स्वचित्रेण पवित्रेण वसु सूर्यस्ते मधुक्षरन्ति सिन्धवः माध्वीरसन्तोषदेः मधुनक्तमधो साधुक्पवस्तथिव्याय जन्मने स्वादुरिन्द्राय जनिमा विभक्तेः बहुन्दुक्पभकापधापराहो अभ्येतरेपन्नः द्राक्षः खर्जूरः स्नानं समर्पयामि अतमूलमन्त्रेण शुद्धोदकेन स्नापयामि वन्दनान् मृत्योपये श्रियं दिव्यबलगन्धं धारयामि आयनेते गन्धाढ्योधोपवक्तमः आग्रे सर्वदेवानां धोपोऽयं मृदुक्यताम् ओम यक्पलिनीर्यापलापुष्पाया च पुष्पिनीः बृहस्दानमुञ्चं दघम्मसः श्री कामाक्षी समेता एकाम्बरेश्वर स्वामिने नमः। नारिकेलः फलाय च पशुपतये च नमो उग्राय च भीमाय च नमो अग्रे वदाय च दूरे वदाय च नमो हन्त्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमः साराय नमः शम्भवे च समर्पयामि आवाहयामि आसनं समर्पयामि पादयोः पाद्यं पाद्यं समर्पयामि हस्तयोः अर्घ्यवर्घ्यं समर्पयामि मुखाम्बुजे आचमनं समर्पयामि धूपोऽयं मृदुक्यतां दिव्यधूपमाघ्रापयामि दशाङ्गुलधूपं दर्शयामि घोरघोरं करुणावतारं संसारसारं भजगेन्द्रहारं सदा वसन्तं हृदयारविन्दे भुवं भुवामि सहितं नमामि। श्रीमन्महादेवताभ्यो नमः। श्री कामाक्षी समेत एकाम्बरेश्वर स्वामिने नमः। दिव्यां कर्पूरमङ्गलप्रद नीराजनं दर्शयामि अर्घ्यं समर्पयामि। शिवसाम्बजे नमः। पार्वतीपतये शंभान पार्वतीपतये। श्री कामाक्षी समेत एकाम्बरेश्वर स्वामी महाराज के। श्री कामाक्षी समेत एकाम्बरेश्वर स्वामिने नमः। ध्यान आवाहनादि सर्वोपचारं भक्तोपचार पूजा आचरिष्ये।